श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे वयं तत्र त्रुटच्छेदने, कुट इत्येके, गलस्रवणे, भल आभण्डने, कूट आप्रदाने, अवसादने इत्येके, कुट्टप्रतापने, वञ्चुप्रलम्भने, वृषशक्तिबन्धने, मदतृप्तियोगे, दिवुपरिकूजने, गृविज्ञाने, विदचेतनाख्याननिवासेषु इति एतान् धातून् पठितवन्तः। तत्र विदधातुः समग्रे धातुपाठे त्रिचतुरेषु गणेषु पठितः वर्तते। अतः सर्वेषामपि अर्थसङ्ग्रहः एकेन श्लोकेन ग्रन्थकारेण कृतः। सत्तायां विद्यते ज्ञाने, वेत्ति विन्ते विचारणे, विन्दते विन्दति प्राप्तौ, शन्लुक्ष्णं शेष्विदं क्रमात् इति। ततः चर्च अध्ययने इति धातुः पठितः। ततः बुक्क भाषणे इति धातुः पठ्यमानः अस्ति। अस्य धातोः लट आरभ्य लुटं यावत् रूपाणि अस्माभिः उक्तानि। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। धात्वर्थे इति करोति इत्यर्थे आचष्टे इत्यर्थे वेत्यर्थः, न च तत्करोति तदाचष्टे इत्येव प्रातिपदिकात् निचसिद्ध इति वाच्यम् आकुस्मादात्मनेपदिनः इति आत्मनेपदनियमार्थत्वात्। इत्याकुस्मीयाः इति आकुस्मीयगणीयाः आत्मनेपदिनः ये भवन्ति धातुनः ते अस्माभिः अत्र चुरादौ पठिताः। तदनन्तरं तदेव पुनः वयम् उभयपदिनः धातून् पठितुम् आरब्धवन्तः स्मः। तत्र इदानीं बुक्क इति धातोः विषये पठनं जायमानम् अस्ति। तत्र अयम् अस्माकं क्रमे 12 पाठः अभूत्। अधुना तावत् चुरादिप्रकरणस्यास्य त्रयोविंशतितमः पाठः आरब्धो भवति। बुक् धातोः लृट आरभ्यरूपाणि वक्तव्यानि सन्ति। अतः तत्र अग्रे आरभेमहि। लृटि परस्मैपदपक्षे बुक्कयिष्यति, बुक्कयिष्यतः, बुक्कयिष्यन्ति, बुक्कयिष्यसि, बुक्कयिष्यथः, बुक्कयिष्यथ, बुक्कयिष्यामि, बुक्कयिष्यावः, बुक्कयिष्यामः। आत्मनेपदपक्षे बुक्कयिष्यते, बुक्कयिष्येते, बुक्कयिष्यन्ते, बुक्कयिष्यसे, बुक्कयिष्येथे, बुक्कयिष्यध्वे, बुक्कयिष्ये, बुक्कयिष्यावहे, बुक्कयिष्यामहे। ततः लोटि परस्मैपदपक्षे बुक्कयतु, बुक्कयतात्, बुक्कयतां, बुक्कयन्तु, बुक्कय, बुक्कयतात्, बुक्कयतं, बुक्कयत, बुक्कयानि, बुक्कयाव, बुक्कयाम। आत्मनेपदपक्षे बुक्कयतां, बुक्कयेतां, बुक्कयन्तां, बुक्कयस्व, बुक्कयेथां, बुक्कयध्वं, बुक्कयै, बुक्कयावहै, बुक्कयामहै। ततः लङि परस्मैपदपक्षे अबुक्कयत्, अबुक्कयताम्, अबुक्कयन्, अबुक्कयः, अबुक्कयतम्, अबुक्कयत,
अबुक्कयम् अबुक्कयाव अबुक्कयाम आत्मनेपदपक्षे अबुक्कयता अबुक्कयेताम् अबुक्कयन्त अबुक्कयथाः अबुक्कयेथाम् अबुक्कयध्वम् अबुक्कये अबुक्कयावहि अबुक्कयामहि। ततः विधिनीपरस्मैपदपक्षे बुक्कयेत बुक्कयेतां बुक्कयेयुः बुक्कयेः बुक्कयेतं बुक्कयेत बुक्कयेयं बुक्कयेव बुक्कयेम आत्मनेपदपक्षे बुक्कयेत बुक्कयेयातां बुक्कयेरन् बुक्कयेथाः बुक्कयेयाथां बुक्कयेध्वं बुक्कयेय बुक्कयेवहि बुक्कयेमहि। आशीर्लिङ्गीपरस्मैपदपक्षे बुक्क्यात् बुक्क्यास्तां बुक्क्यासुः बुक्क्याः बुक्क्यास्तं बुक्क्यास्त बुक्क्यासं बुक्क्यास्व बुक्क्यास्म आत्मनेपदपक्षे बुक्कयिषीष्ट बुक्कयिषीयास्तां बुक्कयिषीरन् बुक्कयिषीष्ठाः बुक्कयिषीयास्थां बुक्कयिषीढ्वं बुक्कयिषीय बुक्कयिषीवहि बुक्कयिषीमहि। ततः लुङि परस्मैपदपक्षे अबुबुक्कत् अबुबुक्कत अबुबुक्कताम् अबुबुक्कन् अबुबुक्कः अबुबुक्कतम् अबुबुक्कत अबुबुक्कम् अबुबुक्काव अबुबुक्काम आत्मनेपदपक्षे अबुबुक्कता अबुबुक्केताम् अबुबुक्कन्त अबुबुक्कथाः अबुबुक्केथाम् अबुबुक्कध्वम् अबुबुक्के अबुबुक्कावहि अबुबुक्कामहि। ततः लृङि परस्मैपदपक्षे अबुक्कयिष्यत अबुक्कयिष्यत् अबुक्कयिष्यताम् अबुक्कयिष्यन् अबुक्कयिष्यः अबुक्कयिष्यतम् अबुक्कयिष्यत अबुक्कयिष्यम् अबुक्कयिष्याव अबुक्कयिष्याम आत्मनेपदपक्षे अबुक्कयिष्यत अबुक्कयिष्येताम् अबुक्कयिष्यन्त अबुक्कयिष्यथाः अबुक्कयिष्येथाम् अबुक्कयिष्यध्वम् अबुक्कयिष्ये अबुक्कयिष्यावहि अबुक्कयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते शब्द उपसर्गात् आविष्कारे च उपसर्गादौ आविष्कारे च एवं खलु नाम उपसर्गाद् आविष्कारे अस्मिन् विषये व्याख्याता स्पष्टीकरणं कुर्वन्नस्ति। उपसर्गात् आविष्कारे प्रायः इति छेदः अत्र कर्तव्यः। कथयति उपसर्गात् परः शब्दधातुः आविष्कारे वर्तते इत्यर्थः। उपसर्गः अत्र योज्यते इति तर्हि आविष्कारार्थे अयं धातुः भवति। चादभाषणे एवं खलु अनुपसर्गात् चेति अनुपसर्गात् परोपि शब्दधातुः णिचः लभते इत्यर्थः। णिचं लभते इत्यर्थः। आविष्कारे इत्यस्यैव अनुवृत्त्यर्थं पृथगुक्तिः एवं खलु। परन्तु आविष्कारे इत्यस्य एव अनुवृत्त्यर्थं पृथगुक्तिः इत्युच्यते खलु। परन्तु तत्र आविष्करणं तु इतः प्राक्तनधातुषु नोक्तं खलु। इतः पूर्वं तु मानस्तम्भे युजुगुप्सायां कुस्मनाम्नो वा ततः चर्च अध्ययने बुक्कभाषणे इति एते किल दृश्यन्ते धातवः। तत्र पुनश्च अन्योपि एकः विषयः चाद् भाषणे इत्युच्यते। तत्र भाषणार्थोपि नास्ति खलु इत्यपि ग्रन्थकारस्य विषयः चिन्तनीयः। यतोहि इतः पूर्वं तु भषणार्थः उक्तः अस्ति। शुनकाः यथा भषन्ति खलु तस्मिन् अर्थे उक्तः वर्तते अर्थः। अतः भाषणार्थः चकारसामर्थ्यात् पृथगेव ग्राह्यः वा इति ग्रन्थकारस्य विवक्षा वा इति द्रष्टव्यम्। एवं किल
अपि च व्याख्याता तु यद् कथयन्नस्ति तत्तु प्रायः न युज्यते इति भाति, तथापि चिन्तनीयं। किमुक्तम्? अनुपसर्गात् परः अपि शब्दधातुः णिचन् लभते इत्यर्थः। अस्तु, तदङ्गीकुर्मः। आविष्कारे इत्यस्य एव अनुवृत्त्यर्थं पृथगुक्तिः, एवं खलु? परन्तु आविष्कारे इत्यस्य अनुवर्तनं क्व? अग्रिमेषु धातुषु वा अथवा अत्रैव? तथा तु न। अस्तु, कथयन्नस्ति अग्रे व्याख्याता किं कथयन्नस्ति इति पश्यामः। कथयति आविष्कारे ततः पूर्वम् अवतरणिका काचित् अस्ति। कथयति शब्द आविष्कारे च इत्येतावति एव उक्ते अनुपसर्गात् भाषणेऽपि स्यात् तदाह आविष्कारे इत्येव। शब्द आविष्कारे च इत्येतावत्येव उक्ते, परन्तु मूले किमुक्तम्? उपसर्गाद् आविष्कारे च इत्युक्तमस्ति, एवं खलु? अतः नाम तत्र मूले इदमपि उक्तं खलु, अनुपसर्गात् च आविष्कारे इत्येव। नाम अनुपसर्गाच्च आविष्कारे एव भवति नाम इति मूले यदुक्तम् अस्ति किल, तत्र आदौ मूले एव अवधानं कुर्मः। किमुक्तं पश्यन्तु। उपसर्गाद् आविष्कारे च इत्युक्तं खलु। चाद् भाषणे, तर्हि भाषणे नाम इति भाषणार्थः अत्र पृथक्तया एव ग्राह्यः। अनुवृत्त्या चकारग्रहणेन भाषणार्थः स्वीकृतः इति तु भवितुं नार्हति, यतोहि गतेषु धातुषु भाषणार्थः नास्ति, भषणार्थस्तु अस्ति। भषणार्थे तु अयं धातुः न। अस्तु, अग्रे कथयति प्रतिश्रुतम् आविष्करोति इत्यर्थः। प्रतिश्रुतं यद् अस्ति तस्य आविष्करणं करोति, केनापि उक्तं तद् श्रुतं, तद् श्रुत्वा तस्य आविष्करणं नाम वचनविशेषस्य दानं करोति इति भावः। अग्रे कथयति अनुपसर्गाच्च आविष्कारे इत्येव। अनुपसर्गः यदि नास्ति तर्हि तु आविष्कारे एव भवति। तत्र चकारग्रहणसामर्थ्यात् भाषणार्थे अपि भवति। भाषणार्थः तर्हि अत्र प्रकृते चकारग्रहणसामर्थ्यादेव व्याख्येयः, अनुवृत्त्या तु न इति तु तत्र द्रष्टव्यम्। अधुना व्याख्यातारं पश्यामः। कथयति उपसर्गादिति उपसर्गात् परः शब्दधातुः आविष्कारे वर्तते इत्यर्थः। अस्तु, अनुपसर्गात् चेति नाम अनुपसर्गात् परोऽपि शब्दधातुः णिचन् लभते इत्यर्थः। अस्तु, अग्रे कथयति आविष्कारे इत्यस्य एव अनुवृत्त्यर्थं पृथगुक्तिः। इदानीम् एषः आविष्कारे इत्येतस्य अनुवर्तनं क्व इच्छति वा न वा? यतोहि पूर्वम् आविष्कारार्थः नोक्तः अस्ति खलु। अतः व्याख्यातुः एषा पङ्क्तिः चिन्तनीया। अग्रे कथयति शब्द आविष्कारे च इत्येतावति एव उक्ते अनुपसर्गात् भाषणे स्यात्। अस्तु, एतत् अवगम्येत, एतद् अङ्गीकुर्मः। नाम अनुपसर्गात् भाषणार्थे अपि स्यात्। यदि अत्रैव भाषणार्थः कल्प्यमानः अस्ति तर्हि अनुवृत्त्या तु भाषणार्थोऽपि न लभ्यते अत्र, तदाह आविष्कारे इत्येव। अतः द्वित्राः विषयाः अत्र व्याख्यायां संशयास्पदाः वर्तन्ते इति भाति। विस्तरार्थम् उद्ग्रन्थः अपि द्रष्टुं शक्यः। अस्तु, रूपाणि वदामः। शब्दधातुः ण्यन्तः शब्दी इत्येवं भवति। अतः तस्य लटः रूपं प्रदत्तं वर्तते शब्दयति। तत्रापि परस्मैपदपक्षे इदं रूपं प्रदत्तम् अस्ति। अस्तु, रूपाणि वदामः। शब्दयति शब्दयतः शब्दयन्ति शब्दयसि शब्दयथः शब्दयथ शब्दयामि शब्दयावः शब्दयामः। प्रतिति उपसर्गं योजयामश्चेत् प्रतिशब्दयति इत्यादीनि रूपाणि भवन्त्येव। अस्तु,
आत्मनेपदपक्षे शब्दयते शब्दयेते शब्दयन्ते शब्दयसे शब्दयेथे शब्दयध्वे शब्दये शब्दयावहे शब्दयामहे। लीटिपरस्मैपदपक्षे शब्दयाञ्चकार शब्दयाञ्चक्रतुः शब्दयाञ्चक्रुः शब्दयाञ्चकर्थ शब्दयाञ्चक्रतुः शब्दयाञ्चक्रा शब्दयाञ्चकार शब्दयाञ्चकर शब्दयाञ्चकृव शब्दयाञ्चकृम। ततः भुवः अनुप्रयोगे शब्दयां बभूव शब्दयां बभूवतुः शब्दयां बभूवुः शब्दयां बभूविथ शब्दयां बभूवथुः शब्दयां बभूव शब्दयां बभूव शब्दयां बभूविव शब्दयां बभूविम। असः अनुप्रयोगे शब्दयामास शब्दयामासतुः शब्दयामासुः शब्दयामासिथ शब्दयामासतुः शब्दयामासा शब्दयामास शब्दयामासिव शब्दयामासिम। लुटिपरस्मैपदपक्षे शब्दयिता नैव लिटि आत्मनेपदपक्षे शब्दयाञ्चक्रे शब्दयाञ्चक्राते शब्दयाञ्चक्रिरे शब्दयाञ्चकृषे शब्दयाञ्चक्राथे शब्दयाञ्चकृड्वे शब्दयाञ्चक्रे शब्दयाञ्चकृवहे शब्दयाञ्चकृमहे। आत्मनेपदपक्षे नैव लुटिपरस्मैपदपक्षे शब्दयिता शब्दयितारौ शब्दयितारः शब्दयितासि शब्दयितास्थः शब्दयितास्था शब्दयितास्मि शब्दयितास्वः शब्दयितास्मः। आत्मनेपदपक्षे शब्दयिता शब्दयितारौ शब्दयितारः शब्दयितासे शब्दयितासाथे शब्दयिताध्वे शब्दयिताहे शब्दयितास्वहे शब्दयितास्महे। लृटिपरस्मैपदपक्षे शब्दयिष्यति शब्दयिष्यतः शब्दयिष्यन्ति शब्दयिष्यसि शब्दयिष्यथः शब्दयिष्यथा शब्दयिष्यामि शब्दयिष्यावः शब्दयिष्यामः। आत्मनेपदपक्षे शब्दयिष्यते शब्दयिष्येते शब्दयिष्यन्ते शब्दयिष्यसे शब्दयिष्येथे शब्दयिष्यध्वे शब्दयिष्ये शब्दयिष्यावहे शब्दयिष्यामहे। ततः लोटिपरस्मैपदपक्षे शब्दयतु शब्दयतात् शब्दयतां शब्दयन्तु शब्दय शब्दयतात् शब्दयतं शब्दयता शब्दयानि शब्दयाव शब्दयाम। आत्मनेपदपक्षे शब्दयतां शब्दयेतां शब्दयन्तां शब्दयस्व शब्दयेथां शब्दयध्वं शब्दयै शब्दयावहै शब्दयामहि। लङिपरस्मैपदपक्षे अशब्दयत् अशब्दयताम् अशब्दयन् अशब्दयः अशब्दयतम् अशब्दयता अशब्दयम् अशब्दयाव अशब्दयाम। आत्मनेपदपक्षे अशब्दयता अशब्दयेताम् अशब्दयन्ता अशब्दयथाः अशब्दयेथाम् अशब्दयध्वम् अशब्दये अशब्दयावहि अशब्दयामहि। विधिलिङ्गिपरस्मैपदपक्षे शब्दयेत् शब्दयेतां शब्दयेयुः शब्दयेः शब्दयेतं शब्दयेता शब्दयेयं शब्दयेव शब्दयेम। आत्मनेपदपक्षे शब्दयेता शब्दयेयातां शब्दयेरन् शब्दयेथाः शब्दयेयाथां शब्दयेध्वं शब्दयेय शब्दयेवहि शब्दयेमहि। आशीलिङ्गिपरस्मैपदपक्षे शब्द्यात् शब्द्यास्तां शब्द्यासुः शब्द्याः शब्द्यास्तं शब्द्यास्ता शब्द्यासं शब्द्यास्व शब्द्यास्म। आत्मनेपदपक्षे शब्दयिषीष्ट शब्दयिषीयास्तां शब्दयिषीरन् शब्दयिषीष्ठाः शब्दयिषीयास्थां शब्दयिषीढ्वं शब्दयिषीय शब्दयिषीवहि शब्दयिषीमहि। ततः लुङि परस्मैपदपक्षे अशशब्दत् अशशब्दताम् अशशब्दन् अशशब्दः अशशब्दतम् अशशब्दता अशशब्दम् अशशब्दाव अशशब्दाम। आत्मनेपदपक्षे अशशब्दता अशशब्देताम् अशशब्दन्ता अशशब्दथाः अशशब्देथाम् अशशब्दध्वम् अशशब्दे अशशब्दावहि अशशब्दामहि। लृङिपरस्मैपदपक्षे अशब्दयिष्यत् अशब्दयिष्यताम् अशब्दयिष्यन् अशब्दयिष्यः अशब्दयिष्यतम् अशब्दयिष्यता अशब्दयिष्यम् अशब्दयिष्याव अशब्दयिष्याम। आत्मनेपदपक्षे अशब्दयिष्यता अशब्दयिष्येताम् अशब्दयिष्यन्ता अशब्दयिष्यथाः अशब्दयिष्येथाम् अशब्दयिष्यध्वम् अशब्दयिष्ये अशब्दयिष्यावहि अशब्दयिष्यामहि। तदनन्तरम् अग्रे धातुः भवति कणनिमीलने इति। निमीलनार्थकः एषः धातुः भवति। नाम नेत्रयोः निमीलनं कुर्मः।
तादृशे अर्थे अत्र णिचि परतः उपधः वृद्धौ च सत्यां काणि इति धातुः भवति। तस्य लटि काणयति काणयतः काणयन्ति काणयसि काणयथः काणयथ काणयामि काणयावः काणयामः इति परस्मैपदे आत्मनेपदे काणयते काणयेते काणयन्ते काणयसे काणयेथे काणयध्वे काणये काणयावहे काणयामहे इति लटि लीटि परस्मैपदपक्षे काणयाञ्चकार काणयाञ्चक्रतुः काणयाञ्चक्रुः काणयाञ्चकर्थ काणयाञ्चक्रतुः काणयाञ्चक्र काणयाञ्चकार काणयाञ्चकर काणयाञ्चकृप काणयाञ्चकृम भुवः अनुप्रयोगे काणयां बभूव काणयां बभूवतुः काणयां बभूवुः काणयां बभूविध काणयां बभूवत्थुः काणयां बभूव काणयां बभूव काणयां बभूविव काणयां बभूविम असः अनुप्रयोगे काणयामास काणयामासतुः काणयामासुः काणयामासिध काणयामासथुः काणयामास काणयामास काणयामासिव काणयामासिम ततः आत्मनेपदपक्षे काणयाञ्चक्रे काणयाञ्चक्राते काणयाञ्चक्रिरे काणयाञ्चकृषे काणयाञ्चक्राथे काणयाञ्चकृध्वे काणयाञ्चक्रे काणयाञ्चकृवहे काणयाञ्चकृमहे लुटि परस्मैपदपक्षे काणयिता काणयितारौ काणयितारः काणयितासि काणयितास्थः काणयितास्था काणयितास्मि काणयितास्वः काणयितास्मः आत्मनेपदपक्षे काणयिता काणयितारौ काणयितारः काणयितासे काणयितासाथे काणयिताध्वे काणयिताहे काणयितास्वहे काणयितास्महे लृटि परस्मैपदपक्षे काणयिष्यति काणयिष्यतः काणयिष्यन्ति काणयिष्यसि काणयिष्यथः काणयिष्यथ काणयिष्यामि काणयिष्याव काणयिष्याम आत्मनेपदपक्षे काणयिष्यते काणयिष्येते काणयिष्यन्ते काणयिष्यसे काणयिष्येथे काणयिष्यध्वे काणयिष्ये काणयिष्यावहे काणयिष्यामहे लोटि परस्मैपदपक्षे काणयतु काणयतात् काणयतां काणयन्तु काणय काणयतात् काणयतं काणयत काणयानि काणयाव काणयाम आत्मनेपदपक्षे काणयतां काणयेतां काणयन्तां काणयस्व काणयेथां काणयध्वं काणयै काणयावहै काणयामहै लङि परस्मैपदपक्षे अकाणयत् अकाणयताम् अकाणयन् अकाणयः अकाणयतम् अकाणयत अकाणयम् अकाणयाव अकाणयाम आत्मनेपदपक्षे अकाणयत अकाणयेताम् अकाणयन्त अकाणयथाः अकाणयेथाम् अकाणयध्वम् अकाणये अकाणयावहि अकाणयामहि विधिलिङि परस्मैपदपक्षे काणयेत् काणयेतां काणयेयुः काणयेः काणयेतं काणयेत काणयेयं काणयेव काणयेम आत्मनेपदपक्षे काणयेत काणयेयातां काणयेरन् काणयेथाः काणयेयाथां काणयेध्वं काणयेय काणयेवहि काणयेमहि आशीर्लिङि परस्मैपदपक्षे काण्यात् काण्यास्तां काण्यासुः काण्याः काण्यास्तं काण्यास्त काण्यासं काण्यास्व काण्यास्म आत्मनेपदपक्षे काणयिषीष्ट काणयिषीयास्तां काणयिषीरन् काणयिषीष्ठाः काणयिषीयास्थां काणयिषीध्वं काणयिषीय काणयिषीवहि काणयिषीमहि इति इमानि रूपाणि आशीलिङि भवन्ति लुङि कश्चन विशेषः उच्यमानः अस्ति तत्र मूले उक्तं णौचङ्ग्योपधाय ह्रस्वः एवं खलु चङ्परिणोपधाय ह्रस्वः इति विषयः पूर्वं पठितः अस्ति खलु काण्यादीनां वा इति विकल्प्यते व्याख्याता कथयति इदं वार्तिकं भ्राजभासभाष इति सूत्रे भाष्ये पठितं काणि राणि श्राणि भाणि हेठि लोपयः षट्काण्यादयः काणि राणि श्राणि भाणि हेठि
पञ्चैव जातः खलु। काणि राणि ह्राणि भाणि हेठि लोपयां लोपि इत्यपि अस्ति सम्यक्। षट्काण्यादयः इति भाष्यं। नाम तदेव णौचङ्ग्योपधायः ह्रस्वः इत्यनेन यत् कार्यं क्रियते तद् प्रकृते विकल्प्यते। अतः अचीकणत् इति दीर्घयुक्तः प्रयोगः एकः अत्र भवति। अचकाणत् इति च अपरः प्रयोगः। व्याख्याता कथयन्नस्ति अचीकणदिति कथयति ह्रस्वत्वपक्षे। एतत् दीर्घत्वपक्षे न ह्रस्वत्वपक्षे लघुपरकत्वात् अभ्यासस्य सन्वत्वमिति भावः। एवं खलु। सन्वत्वं भवति यदि तर्हि तदेव अत्र दीर्घो लघोः इत्यस्यापि प्रवृत्तिः भवति। नाम सन्यतः दीर्घो लघोः इत्यस्यापि प्रवृत्तिः भवति इति भावः। एवं खलु। सन्वत्वं नाम लघुपरकत्वं किमुक्तं ह्रस्वत्वपक्षे लघुपरकत्वात् अभ्यासस्य सन्वत्वम्। एवं खलु। तर्हि यस्मिन् पक्षे ह्रस्वत्वं न भवति तत्र सन्वद्भावोऽपि न भवति। नाम एवं प्रकृते उक्तं ह्रस्वत्वपक्षे लघुपरत्वात् अभ्यासस्य सन्वत्वम्। एवं खलु। यस्मिन् पक्षे ह्रस्वः एव न भवति तत्र लघुपरकत्वाभावात् अभ्यासस्य सन्वत्वमपि न भवति। ततः सन्यतः दीर्घो लघुः इत्यादिकमपि न प्रवर्तते। ततः सामान्यतया अभ्यासस्य ह्रस्वः भवति अचकाणत् इति प्रवर्तते इति भावः। समीचीनम्। अस्तु, अत्र रूपाणि वदामः। ह्रस्वपक्षे अचीकणत् अचीकणताम् अचीकणन् अचीकणः अचीकणतम् अचीकणत अचीकणम् अचीकणाव अचीकणाम इति परस्मैपदपक्षे। अचीकणत अचीकणेताम् अचीकणन्त अचीकणथाः अचीकणेथाम् अचीकणध्वम् अचीकणे अचीकणावहि अचीकणामहि इति आत्मनेपदपक्षे। ततः लुङि नाम ह्रस्वाभावपक्षे परस्मैपदे अचकाणत् अचकाणताम् अचकाणन् अचकाणः अचकाणतम् अचकाणत अचकाणम् अचकाणाव अचकाणाव अचकाणाम आत्मनेपदपक्षे अचकाणत अचकाणेताम् अचकाणन्त अचकाणथाः अचकाणेथाम् अचकाणध्वम् अचकाणे अचकाणावहि अचकाणामहि। लृङि परस्मैपदपक्षे अकाणयिष्यत् अकाणयिष्यताम् अकाणयिष्यन् अकाणयिष्यः अकाणयिष्यतम् अकाणयिष्यत अकाणयिष्यम् अकाणयिष्याव अकाणयिष्याम आत्मनेपदपक्षे अकाणयिष्यत अकाणयिष्येताम् अकाणयिष्यन्त अकाणयिष्यथाः अकाणयिष्येथाम् अकाणयिष्यध्वम् अकाणयिष्ये अकाणयिष्यावहि अकाणयिष्यामहि इति कश्चन विशेषः अत्र वर्तते। इदानीम् अग्रिमं धातुं पश्यामः। व्याख्याता तु अग्रे अग्रिमं विषयं कथयन्नस्ति। सः विषयः यदा उपस्थितः भविष्यति तदा द्रक्ष्यामः। अस्तु, अग्रे धातुः वर्तते जभिनाशने इदित् वर्तते। अतः णिजपक्षे णिजभावपक्षे उभयथापि अत्र रूपाणि भविष्यन्ति। आम्, ण्यन्तः नुमि च सति जम्भि इति धातुः भवति नाशनार्थकः। अतः लटि परस्मैपदपक्षे जम्भयति जम्भयतः जम्भयन्ति जम्भयसि जम्भयथः जम्भयथ जम्भयामि जम्भयावः जम्भयामः आत्मनेपदपक्षे जम्भयते जम्भयेते जम्भयन्ते जम्भयसे जम्भयेथे जम्भयध्वे जम्भये जम्भयावहे जम्भयामहे। लिटि परस्मैपदपक्षे जम्भयान् चकार जम्भयान् चक्रतुः जम्भयान् चक्रुः जम्भयान् चकर्थ जम्भयान् चक्रतुः जम्भयान् चक्र जम्भयान् चकार जम्भयान् चकर जम्भयान् चक्रुव जम्भयान् चक्रुम। भुवि लिटि
तत्र जम्भयां बभूव जम्भयां बभूवतुः जम्भयां बभूवुः जम्भयां बभूविथ जम्भयां बभूवथुः जम्भयां बभूव जम्भयां बभूव जम्भयां बभूविव जम्भयां बभूविम। असिलिटि जम्भयामास जम्भयामासतुः जम्भयामासुः जम्भयामासिथ जम्भयामासथुः जम्भयामास जम्भयामास जम्भयामासिव जम्भयामासिम। आत्मनेपदपक्षे जम्भयाञ्चक्रे जम्भयाञ्चक्राते जम्भयाञ्चक्रिरे जम्भयाञ्चकृषे जम्भयाञ्चक्राथे जम्भयाञ्चकृड्भे जम्भयाञ्चक्रे जम्भयाञ्चकृवहे जम्भयाञ्चकृमहे। लुटि परस्मैपदपक्षे जम्भयिता जम्भयितारौ जम्भयितारः जम्भयितासे जम्भयितासि जम्भयितासाथे नैव जम्भयितासि जम्भयितास्थः जम्भयितास्थ जम्भयितास्मि जम्भयितास्वः जम्भयितास्मः। आत्मनेपदपक्षे जम्भयिता जम्भयितारौ जम्भयितारः जम्भयितासे जम्भयितासाथे जम्भयिताध्वे जम्भयिताहे जम्भयितास्वहे जम्भयितास्महे। ततः लृटि परस्मैपदपक्षे जम्भयिष्यति जम्भयिष्यतः जम्भयिष्यन्ति जम्भयिष्यसि जम्भयिष्यथः जम्भयिष्यथ जम्भयिष्यामि जम्भयिष्यावः जम्भयिष्यामः। तदनन्तरं आत्मनेपदपक्षे जम्भयिष्यते जम्भयिष्येते जम्भयिष्यन्ते जम्भयिष्यसे जम्भयिष्येथे जम्भयिष्यध्वे जम्भयिष्ये जम्भयिष्यावहे जम्भयिष्यामहे। ततः लोटि परस्मैपदपक्षे जम्भयतु जम्भयतात जम्भयतां जम्भयन्तु जम्भय जम्भयतात जम्भयतं जम्भयत जम्भयानि जम्भयाव जम्भयाम। आत्मनेपदपक्षे जम्भयतां जम्भयेतां जम्भयन्तां जम्भयस्व जम्भयेथां जम्भयध्वं जम्भयै जम्भयावहै जम्भयामहै। ततः लङि परस्मैपदपक्षे अजम्भयत् अजम्भयताम् अजम्भयन् अजम्भयः अजम्भयतम् अजम्भयत अजम्भयम् अजम्भयाव अजम्भयाम। आत्मनेपदपक्षे अजम्भयत अजम्भयेताम् अजम्भयन्त अजम्भयथाः अजम्भयेथाम् अजम्भयध्वम् अजम्भये अजम्भयावहि अजम्भयामहि। विधिलिङि परस्मैपदपक्षे जम्भयेत जम्भयेतां जम्भयेयुः जम्भयेः जम्भयेतं जम्भयेत जम्भयेयं जम्भयेव जम्भयेम। आत्मनेपदपक्षे जम्भयेत जम्भयेयातां जम्भयेरन् जम्भयेथाः जम्भयेयाथां जम्भयेध्वं जम्भयेय जम्भयेवहि जम्भयेमहि। आशीलिङि परस्मैपदपक्षे जम्भ्यात् जम्भ्यास्तां जम्भ्यासुः जम्भ्याः जम्भ्यास्तं जम्भ्यास्त जम्भ्यासं जम्भ्यास्व जम्भ्यास्म। आत्मनेपदपक्षे जम्भयिषीष्ट जम्भयिषीयास्तां जम्भयिषीरन् जम्भयिषीष्ठाः जम्भयिषीयास्थां जम्भयिषीढ्वं जम्भयिषीय जम्भयिषीवहि जम्भयिषीमहि। लुङि परस्मैपदपक्षे अजजम्भत् अजजम्भताम् अजजम्भन् अजजम्भः अजजम्भतम् अजजम्भत अजजम्भम् अजजम्भाव अजजम्भाम। आत्मनेपदपक्षे अजजम्भता अजजम्भेताम् अजजम्भन्त अजजम्भथाः अजजम्भेथाम् अजजम्भध्वम् अजजम्भे अजजम्भावहि अजजम्भामहि। लृङि परस्मैपदपक्षे अजम्भयिष्यत् अजम्भयिष्यताम् अजम्भयिष्यन् अजम्भयिष्यः अजम्भयिष्यतम् अजम्भयिष्यत अजम्भयिष्यम् अजम्भयिष्याव अजम्भयिष्याम। आत्मनेपदपक्षे अजम्भयिष्यत अजम्भयिष्येताम् अजम्भयिष्यन्त अजम्भयिष्यथाः अजम्भयिष्येथाम् अजम्भयिष्यध्वम् अजम्भयिष्ये अजम्भयिष्यावहि अजम्भयिष्यामहि। णिजभावपक्षे लटि जम्भति जम्भतः जम्भन्ति जम्भसि जम्भत्थः जम्भथ जम्भामि जम्भावः जम्भामः। लिटि जजम्भ जजम्भतुः जजम्भुः जजम्भिथ जजम्भत्थुः जजम्भ जजम्भ जजम्भिव जजम्भिम। लुटि जम्भिता जम्भितारौ जम्भितारः जम्भितासि जम्भितास्थः जम्भितास्थ जम्भितास्मि जम्भितास्वः जम्भितास्मः। लृटि जम्भिष्यति जम्भिष्यतः जम्भिष्यन्ति जम्भिष्यसि जम्भिष्यथः जम्भिष्यथ
जम्भिष्यामि जम्भिष्यावः जम्भिष्यामः लोटी। जम्भतु जम्भतात जम्भतां जम्भन्तु जम्भ जम्भतात जम्भतं जम्भता जम्भानि जम्भाव जम्भाम लङि। अजम्भत अजम्भताम् अजम्भन् अजम्भः अजम्भतम् अजम्भता अजम्भम् अजम्भाव अजम्भाम विधिलिङि। जम्भेत जम्भेतां जम्भेयुः जम्भेः जम्भेतं जम्भेता जम्भेयं जम्भेव जम्भेम आशीर्लिङि। जम्भ्यात् जम्भ्यास्तां जम्भ्यासुः जम्भ्याः जम्भ्यास्तं जम्भ्यास्ता जम्भ्यासं जम्भ्यास्व जम्भ्यास्म लुङि। अजम्भीत अजम्भिष्टाम् अजम्भिषुः अजम्भीः अजम्भिष्टम् अजम्भिष्टा अजम्भिषम् अजम्भिष्व अजम्भिष्म लृङि। अजम्भिष्यत् अजम्भिष्यताम् अजम्भिष्यन् अजम्भिष्यः अजम्भिष्यतम् अजम्भिष्यत अजम्भिष्यम् अजम्भिष्याव अजम्भिष्याम। तदनन्तरम् अग्रे धातुः भवति शूदक्षरणे क्षरणार्थकः। तत्र शोपदेशः भवति, अतः धात्वादेशः सः इति स्मर्तव्यं। लटि लटः रूपमेकं सूदयति इति दत्तं, लुङः च दत्तम् असूषुदत्। अस्य रूपाणि वदामः। लटि परस्मैपदपक्षे सूदयति सूदयतः सूदयन्ति सूदयसि सूदयथः सूदयथ सूदयामि सूदयावः सूदयामः। आत्मनेपदपक्षे सूदयते सूदयेते सूदयन्ते सूदयसे सूदयेथे सूदयध्वे सूदये सूदयावहे सूदयामहे। लिटि परस्मैपदपक्षे सूदयाञ्चकार सूदयाञ्चक्रतुः सूदयाञ्चक्रुः सूदयाञ्चकर्थ सूदयाञ्चक्रतुः सूदयाञ्चक्र सूदयाञ्चकार सूदयाञ्चकर सूदयाञ्चकृव सूदयाञ्चकृम। भुवि लिटि सूदयाञ्चक्रे नैव सूदयां बभूव सूदयां बभूवतुः सूदयां बभूवुः सूदयां बभूविथ सूदयां बभूवथुः सूदयां बभूव सूदयां बभूव सूदयां बभूविव सूदयां बभूविम। सिलिटि सूदयामास सूदयामासतुः सूदयामासुः सूदयामासिथ सूदयामासथुः सूदयामास सूदयामास सूदयामासिव सूदयामासिम। ततः लुटि परस्मैपद नैव लिटि एव आत्मनेपदपक्षे सूदयाञ्चक्रे सूदयाञ्चक्राते सूदयाञ्चक्रिरे सूदयाञ्चकृषे सूदयाञ्चक्राथे सूदयाञ्चकृड्वे सूदयाञ्चक्रे सूदयाञ्चक्रिवहे सूदयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे सूदयिता सूदयितारो सूदयितारः सूदयितासि सूदयितास्थः सूदयितास्थ सूदयितास्मि सूदयितास्वः सूदयितास्मः। आत्मनेपदपक्षे सूदयिता सूदयितारो सूदयितारः सूदयितासे सूदयितासाथे सूदयिताध्वे सूदयिताहे सूदयितास्वहे सूदयितास्महे। लृटि परस्मैपदपक्षे सूदयिष्यति सूदयिष्यतः सूदयिष्यन्ति सूदयिष्यसि सूदयिष्यत्थः सूदयिष्यथ सूदयिष्यामि सूदयिष्यावः सूदयिष्यामः। आत्मनेपदपक्षे सूदयिष्यते सूदयिष्येते सूदयिष्येते सूदयिष्यन्ते सूदयिष्यसे सूदयिष्येथे सूदयिष्यध्वे सूदयिष्ये सूदयिष्यावहे सूदयिष्यामहे। लोटि परस्मैपदपक्षे सूदयतु सूदयतात् सूदयतां सूदयन्तु सूदय सूदयतात् सूदयतं सूदयत सूदयानि सूदयाव सूदयाम। आत्मनेपदपक्षे सूदयतां सूदयेतां सूदयन्तां सूदयस्व सूदयेत्थां सूदयध्वं सूदयै सूदयावहै सूदयामहै। लङि परस्मैपदपक्षे असूदयत् असूदयताम् असूदयन् असूदयः असूदयतम् असूदयत असूदयम् असूदयाव असूदयाम। आत्मनेपदपक्षे असूदयत असूदयेताम् असूदयन्त असूदयथाः असूदयेथाम् असूदयध्वम् असूदये असूदयावहि असूदयामहि। विधिलिङि परस्मैपदपक्षे सूदयेत् सूदयेयाताम्
नैव सूदयेत् सूदयेतां सूदयेयुः सूदयेः सूदयेतं सूदयेत सूदयेयं सूदयेव सूदयेम आत्मनेपदपक्षे सूदयेत सूदयेयातां सूदयेरन् सूदयेथाः सूदयेयाथां सूदयेध्वं सूदयेय सूदयेवहि सूदयेमहि हास्यलिङ्गि परस्मैपदपक्षे सूद्यात् सूद्यास्तां सूद्यासुः सूद्याः सूद्यास्तं सूद्यास्ता सूद्यासं सूद्यास्व सूद्यास्म आत्मनेपदपक्षे सूदयीशीष्ट सूदयीषीयास्तां सूदयीषीरन् सूदयीशीष्ठाः सूदयीषीयास्थां सूदयीषीढ्वं सूदयीषीय सूदयीषीवहि सूदयीषीमहि लुङि परस्मैपदपक्षे असूषुदत् इति रूपं मूले दत्तमस्ति असूषुदताम् असूषुदन् असूषुदः असूषुदतम् असूषुदता असूषुदम् असूषुदाव असूषुदाम आत्मनेपदपक्षे असूषुदता असूषुदेताम् असूषुदन्त असूषुदथाः असूषुदेथाम् असूषुदध्वम् असूषुदे असूषुदावहि असूषुदामहि ततः लृङि परस्मैपदपक्षे असूदयिष्यत् असूदयिष्यताम् असूदयिष्यन् असूदयिष्यः असूदयिष्यतम् असूदयिष्यत असूदयिष्यम् असूदयिष्याव असूदयिष्याम आत्मनेपदपक्षे असूदयिष्यत असूदयिष्येताम् असूदयिष्यन्त असूदयिष्यथाः असूदयिष्येथाम् असूदयिष्यध्वम् असूदयिष्ये असूदयिष्यावहि असूदयिष्यामहि ततः अग्रे धातुः भवति जसु ताडने इति तस्य जासयति जसति इति रूपद्वयं दत्तं वर्तते जसति इति रूपदाने तत्र उदित्करणमेव ज्ञापकम् एकः उदित् धातुः पूर्वं पठितः खलु तत्र एषः विषयः चर्चितः अतः यथा इदित्करणसामर्थ्यात् णिचः पाक्षिकत्वं भवति तद्वद् उदित्करणसामर्थ्यादपि णिचः पाक्षिकत्वं भवति अतः आदौ णिच् पक्षे रूपाणि वदामः ततः णिजभावपक्षे रूपाणि अपि वदिष्यामः लिटि परस्मैपदपक्षे जासयति जासयतः जासयन्ति जासयसि जासयथः जासयथ जासयामि जासयावः जासयामः आत्मनेपदपक्षे जासयते जासयेते जासयन्ते जासयसे जासयेथे जासयध्वे जासये जासयावहे जासयामहे लिटि परस्मैपदपक्षे जासयाञ्चकार जासयाञ्चक्रतुः जासयाञ्चक्रुः जासयाञ्चकर्थ जासयाञ्चक्रतुः जासयाञ्चकार चक्र उत्तमपुरुषे जासयाञ्चक्र जासयान् नैव जासयाञ्चकार जासयाञ्चक्र जासयाञ्चक्रुव जासयाञ्चक्रुव भुवि लिटि जासयां बभूव जासयां बभूवतुः जासयां बभूवुः जासयां बभूविध जासयां बभूवथुः जासयां बभूव जासयां बभूव जासयां बभूविव जासयां बभूविम असि लिटि जासयामास जासयामासतुः जासयामासुः जासयामासिथ जासयामासथुः जासयामास जासयामास जासयामासिव जासयामासिम आत्मनेपदपक्षे जासयाञ्चक्रे जासयाञ्चक्राते जासयाञ्चक्रिरे जासयाञ्चकृषे जासयाञ्चक्राते जासयाञ्चकृढ्वे जासयाञ्चक्रे जासयाञ्चक्रुवहे जासयाञ्चक्रुमहे लुटि परस्मैपदपक्षे जासयिता जासयितारौ जासयितारः जासयितासि जासयितास्थः जासयितास्थ जासयितास्मि जासयितास्वः जासयितास्मः आत्मनेपदपक्षे जासयिता जासयितारौ जासयितारः जासयितासे जासयितासाथे जासयिताध्वे जासयिताहे जासयितास्वहे जासयितास्महे लृटि परस्मैपदपक्षे जासयिष्यति जासयिष्यतः जासयिष्यन्ति जासयिष्यसि जासयिष्यथः जासयिष्यथ जासयिष्यामि जासयिष्यावः जासयिष्यामः आत्मनेपदपक्षे जासयिष्यते जासयिष्येते जासयिष्यन्ते जासयिष्यसे जासयिष्येथे जासयिष्यध्वे
जासयिष्ये जासयिष्यावः जासयिष्यामहे। लोटि परस्मैपदपक्षे जासयतु जासयतात् जासयतां जासयन्तु, जासय जासयतात् जासयतं जासयता, जासयानि जासयाव जासयाम। आत्मनेपदपक्षे जासयतां जासयेतां जासयन्तां, जासयस्व जासयेतां जासयध्वं, जासयै जासयावहै जासयामहै। ततः लुङि परस्मैपदपक्षे नैव लङि परस्मैपदपक्षे अजासयत् अजासयताम् अजासयन्, अजासयः अजासयतम् अजासयत, अजासयम् अजासयाव अजासयाम। आत्मनेपदपक्षे अजासयता अजासयेताम् अजासयन्त, अजासयथाः अजासयेथाम् अजासयध्वम्, अजासये अजासयावहि अजासयामहि। विधिलिङि परस्मैपदपक्षे जासयेत् जासयेयातां नैव जासयेतां जासयेयुः, जासयेः जासयेतं जासयेत, जासयेयं जासयेव जासयेम। आत्मनेपदपक्षे जासयेता जासयेयातां जासयेरन्, जासयेथाः जासयेयाथां जासयेध्वं, जासयेय जासयेवहि जासयेमहि। लुङि आशीर्लिङि परस्मैपदपक्षे जास्यात् जास्यास्तां जास्यासुः, जास्याः जास्यास्तं जास्यास्त, जास्यासं जास्यास्व जास्यास्म। आत्मनेपदपक्षे जासयिषीष्ट जासयिषीयास्तां जासयिषीरन्, जासयिषीष्ठाः जासयिषीयास्तां जासयिषीध्वं, जासयिषीय जासयिषीवहि जासयिषीमहि। लुङि परस्मैपदपक्षे अजीजसत् अजीजसताम् अजीजसन्, अजीजसः अजीजसतम् अजीजसत, अजीजसम् अजीजसाव अजीजसाम। आत्मनेपदपक्षे अजीजसत अजीजसेताम् अजीजसन्त, अजीजसथाः अजीजसेथाम् अजीजसध्वम्, अजीजसे अजीजसावहि अजीजसामहि। लृङि परस्मैपदपक्षे अजासयिष्यत् अजासयिष्यताम् अजासयिष्यन्, अजासयिष्यः अजासयिष्यतम् अजासयिष्यत, अजासयिष्यम् अजासयिष्याव अजासयिष्याम। आत्मनेपदपक्षे अजासयिष्यत अजासयिष्येताम् अजासयिष्यन्त, अजासयिष्यथाः अजासयिष्येथाम् अजासयिष्यध्वम्, अजासयिष्ये अजासयिष्यावहि अजासयिष्यामहि। निजभावपक्षे लटि जसति इति रूपमूले दत्तमस्ति। रूपाणि वदामः। जसति जसतः जसन्ति, जससि जसथः जसथः, जसामि जसावः जसामः। लीटि तु एत्वाभ्यासलोपौ स्मर्तव्यौ यतः सर्वाणि निमित्तानि अत्र सन्ति। अतः जजास जेसतुः जेसुः जेसिथ जेसथुः जेसा, जजास जजस जेसिव जेसिम। एवं खलु। अत एकलमध्यनादेशादेर्लिटि थलि च सेटि। अस्तु। लुटि जसिता जसितारौ जसितारः, जसितासि जसितास्थः जसितास्थ, जसितास्मि जसितास्वः जसितास्मः। लृटि जसिष्यति जसिष्यतः जसिष्यन्ति, जसिष्यसि जसिष्यथः जसिष्यथ, जसिष्यामि जसिष्यावः जसिष्यामः। लोटि जसतु जसतात् जसतां जसन्तु, जस जसतात् जसतं जसत, जसानि जसाव जसाम। लङि अजसत् अजसताम् अजसन्, अजसः अजसतम् अजसता, अजसम् अजसाव अजसाम। विधिलिङि जसेत् जसेतां जसेयुः, जसेः जसेतं जसेत, जसेयं जसेव जसेम। आशीर्लिङि जस्यात् जस्यास्तां जस्यासुः, जस्याः जस्यास्तं जस्यास्त, जस्यासं जस्यास्व जस्याम जस्यास्म। अतो हलादेर्लघोः इति स्मर्तव्यम्। अजासीत् अजसीत् अजासिष्टाम् अजसिष्टाम् अजासिषुः अजसिषुः, अजासीः अजसीः अजासिष्टम् अजसिष्टम् अजासिष्ट अजसिष्ट अजासिषम् अजसिषम् अजासिष्व अजसिष्व अजासिष्म अजसिष्म। लृङि अजसिष्यत् अजसिष्यताम् अजसिष्यन्, अजसिष्यः अजसिष्यतम् अजसिष्यत, अजसिष्यम् अजसिष्याव अजसिष्याम।
अग्रे धातुः वर्तते। पाशबन्धने, बन्धनार्थकः एषः धातुः भवति। णिचि उपधः वृद्धौ पाशि इति धातुः जायते, अतः लिटि परस्मैपदपक्षे क्षन्तव्यः, लटि परस्मैपदपक्षे पाशयति पाशयतः पाशयन्ति पाशयसि पाशयथः पाशयथ पाशयामि पाशयावः पाशयामः। आत्मनेपदपक्षे पाशयते पाशयेते पाशयन्ते पाशयसे पाशयेथे पाशयध्वे पाशये पाशयावहे पाशयामहे। ततः लिटि परस्मैपदपक्षे पाशयाञ्चकार पाशयाञ्चक्रतुः पाशयाञ्चक्रुः पाशयाञ्चकर्थ पाशयाञ्चक्रतुः पाशयाञ्चक्र पाशयाञ्चकार पाशयाञ्चकर पाशयाञ्चक्रुव पाशयाञ्चक्रुम। लिटि भुवि पाशयां बभूव पाशयां बभूवतुः पाशयां बभूवुः पाशयां बभूव नैव पाशयां बभूविथ पाशयां बभूवथुः पाशयां बभूव पाशयां बभूव पाशयां बभूविव पाशयां बभूविम। लिटि असि पाशयामास पाशयामासतुः पाशयामासुः पाशयामासिथ पाशयामासथुः पाशयामास पाशयामास पाशयामासिव पाशयामासिम। लोटि नैव आत्मनेपदपक्षे पाशयाञ्चक्रे पाशयाञ्चक्राते पाशयाञ्चक्रिरे पाशयाञ्चकृषे पाशयाञ्चक्राथे पाशयाञ्चकृढ्वे पाशयाञ्चक्रे पाशयाञ्चक्रुवहे पाशयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे पाशयिता पाशयितारौ पाशयितारः पाशयितासि पाशयितास्थः पाशयितास्थ पाशयितास्मि पाशयितास्वः पाशयितास्मः। आत्मनेपदपक्षे पाशयिता पाशयितारौ पाशयितारः पाशयितासे पाशयितासाथे पाशयिताध्वे पाशयिताहे पाशयितास्वहे पाशयितास्महे। लृटि परस्मैपदपक्षे पाशयिष्यति पाशयिष्यतः पाशयिष्यन्ति पाशयिष्यसि पाशयिष्यथः पाशयिष्यथ पाशयिष्यामि पाशयिष्यावः पाशयिष्यामः। आत्मनेपदपक्षे पाशयिष्यते पाशयिष्येते पाशयिष्यन्ते पाशयिष्यसे पाशयिष्येथे पाशयिष्यध्वे पाशयिष्ये पाशयिष्यावहे पाशयिष्यामहे। लोटि परस्मैपदपक्षे पाशयतु पाशयतात् पाशयतां पाशयन्तु पाशय पाशयतात् पाशयतं पाशयत पाशयानि पाशयाव पाशयाम। आत्मनेपदपक्षे पाशयतां पाशयेतां पाशयन्तां पाशयस्व पाशयेथां पाशयध्वं पाशयै पाशयावहै पाशयामहै। लङि परस्मैपदपक्षे अपाशयत् अपाशयताम् अपाशयन् अपाशयः अपाशयतम् अपाशयत अपाशयम् अपाशयाव अपाशयाम। आत्मनेपदपक्षे अपाशयता अपाशयेताम् अपाशयन्त अपाशयथाः अपाशयेथाम् अपाशयध्वम् अपाशये अपाशयावहि अपाशयामहि। ततः विधिलिङि परस्मैपदपक्षे पाशयेत पाशयेतां पाशयेयुः पाशयेः पाशयेतं पाशयेत पाशयेयं पाशयेव पाशयेम। आत्मनेपदपक्षे पाशयेत पाशयेयातां पाशयेरन् पाशयेथाः पाशयेयाथां पाशयेध्वं पाशयेय पाशयेवहि पाशयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे पाश्यात् पाश्यास्तां पाश्यासुः पाश्याः पाश्यास्तं पाश्यास्त पाश्यासं पाश्यास्व पाश्यास्म। आत्मनेपदपक्षे पाशयीषीष्ट पाशयीषीयास्तां पाशयीषीरन् पाशयीषीष्ठाः पाशयीषीयास्थां पाशयीषीढ्वं पाशयीषीय पाशयीषीवहि पाशयीषीमहि। तदनन्तरं तत्र लुङि परस्मैपदपक्षे अपीपशत् अपीपशताम् अपीपशन् अपीपशः अपीपशतम् अपीपशत अपीपशम् अपीपशाव अपीपशाम। आत्मनेपदपक्षे अपीपशता अपीपशेताम् अपीपशन्त अपीपशथाः अपीपशेथाम् अपीपशध्वम्
अपीपशे अपीपशावहि अपीपशामहि। लृङि परस्मैपदपक्षे अपाशयिष्यत् अपाशयिष्यताम् अपाशयिष्यन् अपाशयिष्यः अपाशयिष्यतम् अपाशयिष्यत अपाशयिष्यम् अपाशयिष्याव अपाशयिष्याम। आत्मनेपदपक्षे अपाशयिष्यत अपाशयिष्यताम् अपाशयिष्यन्त अपाशयिष्यथाः अपाशयिष्येथाम् अपाशयिष्यध्वम् अपाशयिष्ये अपाशयिष्यावहे अपाशयिष्यावहि अपाशयिष्यामहि इति इमानि रूपाणि एतद्धातोः भवन्ति। अग्रे धातुः वर्तते अमरोगे आमयति इति। नान्ये मितो अहेतौ इति निषेधः। नाम अमन्तत्वात् अस्य ह्रस्वत्वं प्राप्तं मितां ह्रस्वः इत्यनेन नैव अमन्तत्वात् मित्त्वं प्राप्तं मितां ह्रस्वः इत्यनेन ह्रस्वत्वं प्राप्तं, परन्तु नान्ये मितो अहेतौ इति गणसूत्रेण मित्त्वनिषेधः, अतः ह्रस्वोऽपि न भवति, अतः उपधावृद्धिः तथैव तिष्ठति इति भावः। आमि इति ण्यन्तः धातुः भवति, यतोहि अत्र उपधावृद्धौ सत्याम् अ इत्यस्य आ इति लभ्यते। लटि परस्मैपदपक्षे आमयति आमयतौ आमयतः आमयन्ति आमयसि आमयथः आमयथ आमयामि आमयावः आमयामः। आत्मनेपदपक्षे आमयते आमयेते आमयन्ते आमयसे आमयेथे आमयध्वे आमये आमयावहे आमयामहे। अत्र मूले इतोपि कश्चन विचारः उच्यमानः अस्ति। कथयति अमगत्यादौ शपि गतः, नाम शब्दिकरणे नाम भ्वादौ अमगत्यादिषु अर्थेषु प्रवृत्तः। कथयति तस्माद् धेतुमण्णौ, नाम हेतुमणिचि परतः न कम्यमि च मां न कम्यवि च माम् इति अत्र जातमस्ति। प्रायः न कम्यमि च माम् इति अस्ति वा इति स्मरामि। अस्तु, इति निषेधः। नाम तत्रापि मित्त्वं न भवति इति भावः। अतः सर्वात्मना आमयति, हेतुमण्णिच वा भवतु चौरादिकस्थः स्वार्थणिच वा भवतु, सर्वस्मिन्नपि पक्षे आमयति इत्येव रूपं भवति। अस्तु, लिटि रूपाणि वदामः। आमयाञ्चकार आमयाञ्चक्रतुः आमयाञ्चक्रुः आमयाञ्चकर्थ आमयाञ्चक्रतुः आमयाञ्चक्र आमयाञ्चकार आमयाञ्चकर आमयाञ्चकृप आमयाञ्चकृम। लिटि भुवि, भुवि लिटि आमयां बभूव आमयां बभूवतुः आमयां बभूवुः आमयां बभूव आमयां बभूविथ आमयां बभूवथुः आमयां बभूव आमयां बभूव आमयां बभूविव आमयां बभूविम। लिटि असि आमयामास आमयामासतुः आमयामासुः आमयामासिथ आमयामासथुः आमयामास आमयामास आमयामासिव आमयामासिम। ततः लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे आमयाञ्चक्रे आमयाञ्चक्राते आमयाञ्चक्रिरे आमयाञ्चकृषे आमयाञ्चक्राथे आमयाञ्चकृध्वे आमयाञ्चक्रे आमयाञ्चक्रुवहे आमयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे आमयिता आमयितारौ आमयितारः आमयितासि आमयितास्थः आमयितास्था आमयितास्मि आमयितास्वः आमयितास्मः। आत्मनेपदपक्षे आमयिता आमयितारौ आमयितारः आमयितासे आमयितासाथे आमयिताध्वे आमयिताहे आमयितास्वहे आमयितास्महे। लृटि परस्मैपदपक्षे आमयिष्यति आमयिष्यतः आमयिष्यन्ति आमयिष्यसि आमयिष्यत्थः आमयिष्यथ आमयिष्यामि आमयिष्यावः आमयिष्यामः। आत्मनेपदपक्षे आमयिष्यते आमयिष्येते आमयिष्यन्ते आमयिष्यसे आमयिष्येथे आमयिष्यध्वे आमयिष्ये आमयिष्यावहे आमयिष्यामहे। लोटि परस्मैपदपक्षे आमयतु आमयतात् आमयतु आमयतात् आमयताम् आमयन्तु आमय आमयतात् आमयतम् आमयत आमयानि आमयाव आमयाम। ततः आत्मनेपदपक्षे आमयताम् आमयेताम् आमयन्ताम् आमयस्व आमयेथाम् आमयध्वम्
आमयै आमयावहै आमयामहै इति इमानि अत्र रूपाणि भवन्ति। अद्यतनपाठे एतावानेव विशेषः भवतु। अस्य धातोः लङ आरभ्य रूपाणि अग्रिमे पाठे वदिष्यामः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 23 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।